Subscribe. अहम श्लोकेषु बृहत्सम छंदेषु गायत्री। ऋतुषु मास वसन्तस्य च शिरः अहम् अस्मि। अस्य श्लोकस्य माध्यमेन श्रीकृष्णेन मार्गशीर्षमासः इति स्वं वर्णितम् अस्ति। अस्मिन् मासे जप तप ध्यान द्वारा सर्वाणि दुष्टानि निराकृतानि भवन्ति इति कथ्यते। अस्मिन् मासे काहना मंत्र जप मात्रेण सर्व कामना सिद्धा भवन्ति। सत्ययुगे देवाः मार्गशीर्षस्य प्रथमे तीर्थो वर्षस्य आरम्भं कुर्वन्ति स्म। मार्गशीर्ष मासे किं कर्तव्यम्? मार्गशीर्ष मासे विष्णुसहस्रनाम भागवत गीता गजेन्द्र मोक्षं च अवश्यं पाठयन्तु। एतेन पूर्वजानां मोक्षः भवति, जीवने सुखम् अपि भवति। मार्गशीर्ष